श्रीवत्सवक्षसे क्षेमङ्कराय सर्वेषां श्रीरङ्गेशाय मङ्गलम् सैकते सह्यकन्यायाः तरङ्गानिलशीतले अधिरङ्गं भुजङ्गेन्द्रे सुखसुप्ताय मङ्गलम् रजताद्रिनिषण्णेन्द्रनीलशैलानुकारिणे शेषे शयाय श्यामाया श्रीरङ्गेशाय मङ्गलम् बाहुमेकं प्रसार्यन्यमुपधायाधिपन्नगम् निद्राणाय जगद्रक्षा जागरूकाय मङ्गलम् परिष्कृतासनां भोजपरस्परतुलाङ्घ्रये स्फुरत्पीताम्बरायास्तु श्रीरङ्गेशाय मङ्गलम् दर्शिताभयमुद्राय भक्तानां तद्विरोधिनां दीप्तदिव्यायुधायास्तु श्रीरङ्गेशाय मङ्गलम् सुस्मिताय सुनासाय सुदृशे सुन्दरभ्रुवे सुललाटकिरीटाय श्रीरङ्गेशाय मङ्गलम् तरङ्गितदयैर्विश्वमपाङ्गैरभिषिञ्चते सम्राजे सर्वलोकानां श्रीरङ्गेशाय मङ्गलम् विधेरिक्ष्वाकुलब्धाय विभीषणकृते पुनः विश्राणिताय रामेण श्रीरङ्गेशाय मङ्गलम् ज्ञानसिद्धाञ्जनेन अस्मद्देशिकैः दर्शिताय मे निधये नित्यपूर्णाय श्रीरङ्गेशाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। जय श्रीमन्नारायण।